दिव्य एकविंशति श्रीमहाविष्णुदिव्यकविंशतिनामावलि एक ॐ प्राणशक्तिप्रदायकाय नमः ॐ भीकरसंसारमोहमकरी दारुणदंष्ट्रखण्डनाय नमः ॐ परमप्रियप्रह्लादभक्तपरित्राणपारीणाय नमः ॐिरण्यकशिपुतमोगुणनिःशेषनिवारणाय नमः ॐ कृततारकामण्डलाधिपति ध्रुवभक्तपरिशोधकाय नमः ॐ दिव्यवैकुण्ठविष्णुपदसिद्धिप्रबोधकाय नमः ॐ सुदर्शनचक्रवलयपरिरक्षित अम्बरीषभक्तस्तुतिपात् य नमः ॐ सूत्राय नमः ॐ सत्त्वगुणशोभितसुग्रीवप्रियमैत्रीबन्धकारणाय नमः ॐ

ॐ अर्जुनज्ञानविज्ञानधननिधानाय नमः ॐ गीताशास्त्रयोगसाधनाविधानाय नमः ॐ आश्रितपाण्डवसोदरराज्यप्रदाताय नमः प्रोक्तविष्णुसहस्रनाम भीष्मभक्तहृन्नेत्राय नमः ॐ मानधनशीघ्रसंरक्षकाय नमः ॐ अज्ञानभरितकौरवकुलकठिनशिक्षकाय नमः नित्यनिरन्तरसत्यवाक्यव्रतधारणाय नमः ॐ प्रतियुगसत्यधर्मसंस्थापनधुरीणाय नमः ॐ निजभक्तशीघ्रचतुरपरिरक्षणातुराय नमः

सर्वजीव प्रतिरूपस्थित मित्र प्रवर्तकाय नमः